ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। अथ एकोनविंशोऽध्यायः। श्रीशुकवाच क्रीडासक्तेषु गोपेषु तद्गावो दूरचारणे स्फेरं चरन्त्यो विवशस्तृणलोभेन गह्वरम् अजागावो महिष्यश्च निर्विशन्त्योपनाद्वरम् इषिकाटविनिर्विवशो क्रद्यन्त्योदावदर्शतः ते पश्यन्त पशून् गोपाः कृष्णरामादयस्तथा जातानुतापत न विदुर्विचिन्वन्तो गवाम्पतिम् तृणेस्तत्खुरदच्छन्नैर्गोष्पदैरङ्कितैर्गवां मार्गमन्वगमन् सर्वे नष्टा जिव्या विचेतसा मुञ्चाटव्यं भ्रष्टमार्गं क्रन्दमानं स्वगोधनं सम्प्राप्य तृषदाश्रान्तस्ततस्ते सन्त्यवर्तयत् आहुता भगवता मेघगम्भीरया गिरा स्वनाम्नां निनदं सत्त्वा प्रतिनेदु प्रहर्षता ततः समन्ताद्वनधूमकेतु यदृच्छयाभूच्छयकृद्वनो कथां समीरितसारथिनो लोमनोन्मके बिलेलिहानं सृजङ्गमान् महान्तमापतन्तं भरतोदवाग्निं गोपाश्च गावा प्रसमीक्ष भीता ओचश्च कृष्णं सबलं सपत्ना यथा हरिमृत्युभ्यार्दता जनः कृष्ण कृष्ण महावीर हे रामामित विक्रम दावाग्नाद युयमानान् प्रपन्नास्नातुमर्हत नूनं तद्बान्धवा कृष्ण न चार्यन्त्यवसेदितं वयं हि सर्वधर्मज्ञ त्वन्नाथास्त्वत्परायणाः। श्रीशुकवाच वचो निशम्य कृपणं बन्धूनां भगवान् हरिनिमीलितमावेष्टलोचनानीत्यभाषत तथेति मिलिताक्षेषु भगवान् अग्निबल्वणं पीत्वा मुखेन तान् कृच्छ्वादियोगादेशो विमोचय ततश्च ते क्षुण्यन्मील्य पुनर्भाण्डीरमापिता निशाम्य विस्मृता आसन्नात्मानं गाश्चमोचिताः कृष्णस्य तद् योगमायानुभावितं दावाग्निरात्मनः क्षेमं वीक्षते पेनिरेमरं गासन्निवर्ते साहान्ये सह रामो जनार्दन वीणुं विरणयन् गोष्ठमकातगोपिरविष्टुतः गोपीनां परमानन्द आसीत् गोविन्ददर्शने क्षणं युगसदमिव यासां येन विनाभवत्। जयश्रीमद्भागवतमहापुराणे पारमिंसां संहितायां दशमस्कन्धे पूर्वार्धे दावाग्निपानं नाम एकोनविंशोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। विंशोऽध्यायः। श्रीशुकवाच तयोस्तदद्भुतं कर्म दावाग्निर्मोक्षमात्मनः गोपाः स्त्रीभ्यः समाचक्षु प्रलम्बपदमेव च गोपवृद्धाश गोप्यश्च तदुपाकर्णविस्पदा मेनिरे देवप्रभरो कृष्णरामो व्रजं गतौ तदा प्राविड् सर्वसत्त्वसमद्वदा विद्योतमानपरिधिर्विस्फुर्जितनवस्थला सान्द्री नीलामुदिर्व्योम सवेद्यस्तनयत्नभिः अस्पष्टज्योतिराच्छन्नं ब्रह्मेव सगुणं बभो अष्टोपासान् वेदं यद् भूम्या शोधमयं वसो स्वगोभिर्गो भोक्तुमारेभे पर्जन्यकालागते तडित्वन्तु महामेघश्चण्डश्वसनवेपदा पीडनं जीवनं यश्च मोचो करुणा एव तव कृशादेवमीडा आसीद् वर्षीयसीमहि यथैव काम्य तव सस्तुनः सम्प्राप्य तत्फलं निशामकेशगद्योतास्तमसा भ्रान्तिनग्रह यथा पापेन बाखण्डा नहि वेदा कलो युगे स्वत्वा पर्जन्यनदं मण्डूकाव्यसृजन्ग्रह तुष्टिं सयाना प्राग्यद्वद् ब्राह्मणानियमात्ते आसन्नत्पथवाहिन्या क्षुद्रनद्यो न सृष्टति पंसो यथा स्वतन्त्रस्य देहद्रवणसम्पदः हरिता परिवेशस्पैरन्द्रियोपेश्वता वत्सलेन्द्रकदच्छायां नृणां श्रीरभूरभे क्षेत्राणि सस्य सम्पद्भिः कर्षकाणां पदं ददुः धनिनामपतापं च दैवाधीनमजातनां जलस्थलोकतः सर्वे नववारी निषेवया आविभ्रदरुचिरं रूपं यथा हरिनिषेवया शरद्भिः सङ्गतः सिन्धुश्चक्षे मे श्वसनोर्माम् अपक्वयोगनश्यत्तं कामात्मां गुणयुग यथा गिरयो वर्षधाराभिर्हन्यमानानभिभ्यथो अभिभूयमानाभ्यसनैर्यथाक्षो यथाधोक्षचेतसः मार्गा बभु सन्दिग्धा स्तृणे छन्नाशङ्कृतः नाभ्यास्यामनश्रुतयो देहे कालहता एव लोकबन्धुषु मेघेषु विद्युतश्चलसौरधः स्थैर्यं न चक्रुकामिन्या पुरुषेषु गुणेषु धनुर्व्यति माहेन्द्रं निर्गुणं च गुणन्यभा व्यक्ते गुणव्यतिकरे गुणवान् पुरुषो यथा नरराजुडवश्चन्न स्वज्योत्स्नाराजदीर्घनैः अहं मत्या भासतया स्वभासा पुरुषो यथा मेघागमोत्सवादिष्ट प्रत्यनन्दचखण्डिनः गृहेषु दत्ता निर्विण्या यथा चतजनागमे पीत्वापहपादपापद्भिरासन्नान्नात्ममूर्तयः प्राक्षामास्तवसहस्रान्ता यथा कामानुसेवया शरस्वशान्तरोधस्सु यशरंगापि सारसा गृहेश्व शान्तकृत्येश ग्राम्या इव दुराश्या जलौघेर्नविद्यन्त्य सेतवो वर्षदीश्वरे पाखण्डिनाम सद्वादिर्वेदमार्गाकलो यथा व्यमञ्चन् वायुर्निर्ना भूतेभ्योथामृतं घ्नाः यथा शिशो विस्पतयः काले काले दुजरिता एवं वनं तद्वरिशिष्टं पक्वखर्जूरजम्बवद् गोगोपाले प्रदौरन्तं सबलप्राविशद्धरी धेनवो मन्दभागन्या ऊधो वारेण धूयसा येयुर्भगवतायुता द्रूतं प्रत्याश्रमस्तनिः बनौकसा प्रमुदिता वनराजिर्मदुच्युता जलधारा गिरे
नासन्नाथदृश्ये गृहा क्वचिद् वनस्पतिर्गोणे गुहायां चाविवर्षति निर्विश्य भगवान् रेमे कन्दमूलफलासनः दद्योतनं समानीतं शल्यां शल्लान्तिके सम्भोजनैर्येव भुजे गोपैः सङ्कर्षणानुदासाद्बलोपरि संविश्य चर्वतो मीलिते क्षणान् तप्तान् वृषान् वत्सतरान् गाश्यस्वोधोपरश्रमाः प्राविट्श्रियं च दाम्बीक्ष सर्वभूतमुदापहं भगवान् पूजयाश्चक्रु आत्मसङ्गमबृङ्गताम् एवं निवसतोस्तस्मिन् रामकेशवयोर्वजेश्वरस्वं भवद्विभ्रा स्वच्छाम्बपरुषानिल श्रदा नीरजोत्पत्त्या नीराणि प्रकृतं यः भ्रष्टानाभिचेतांसि पुनर्योगनिषेवया व्योम्नब्धं भूतशावल्यं भवा पङ्गमपाम्बरं सरज्जहारश्रमणं कृष्णे भक्तिर्यथा शुभं सर्वस्वं जलदाहित्वा विरेजु शुभ्रवर्चसा यथा त्वक्तेषणाशान्ता मुनियो मुक्तकिल्बिषाः गिर्योमुचस्तोयं क्वचिन्ममुचस्रवं यथा ज्ञानामृतं काले ज्ञानिनो ददेन वा नैवाविधं क्षीयमाणं जलं गाधजले चराः यथायुरन्वहं शय्यं नरा मूढाकुटुम्बिन गाधवारिचरास्तापमविन्दशरदर्कजं यथा दरिद्रकपणकुटुम्ब्यवजितेन्द्रिय शनैः शनैर्जयभङ्गं स्थलान्यावां च विरुधा यथा वं मदां धीरा सारे दादश्वनामसो निश्चला तूष्णीं समुद्रस्रतागमे आत्मन्योपरदे सम्यक् मुनिर्भ्यो परगतागमः केदारेभ्यस्तभो गृह्णन् कर्षकाद्रसेतुभिः यथा प्राणे सर्वज्ञान तन्निरोधेन योगिना शरदर्का सुजास्तापान् भूतानामुडुपोहरन् देहाभिमानजम्बोधो मुकुन्दो व्रजोषदां खमशोभत निर्मेघं शरद्विमलतारकं सत्त्वयुक्तं यथाचित्तं शब्दब्रह्मार्थदर्शनम् अखण्डमण्डलोऽव्योम्नि रराजोडुगणेशनिः यथा यदपदे कृष्णो वृष्णिचक्रावतो भुवि आश्लिष्य समशीतोष्णं प्रसूनवनमारुतं जनास्तापं जोर्गोप्यो न कृष्णायतचेतसा गावो मृगा खकानार्य पुष्पिण्यः सदा भवन् अन्वीयमाना स्ववृषे फलेरीशक्रिया एवा उदयश्चन् बारजानि सूर्योत्थाने कुमुद्बना राज्ञातु निर्भयालोका यथा दश्चन्बना नृपा पुरग्रामेष्व्याग्रणेरेन्द्रियस्य महोत्सवे बभो पक्वसस्याढ्या कलाभ्यां नृत्रां हरे बणिं मुनिन् प्रश्नान्तान् निर्गम्यार्थान् प्रपेदिरे वर्षरद्धा सद्या स्वपिण्डान्गालागते जयश्रमद्भागवते महापुराणे पारवंस्यां संगतायां दशमस्कन्धे पूर्वादे प्राविट्शरद्वर्णनं नाम विंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणताक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सध्यन्ति स याति परमां गतिम् ॐ नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अथ एकविंशोऽध्यायः श्रीशुकवाच इत्थं शरत्स्वच्छजलं पद्माकरसुगन्धिनान्यविशद्वायुना वातं सगो गोपालकोच्युतः कुसुमितवनराजसुस्मिभृङ्ग द्विजकुलघुष्ठसरसरिन्महीन्द्रं मधुपतिरवगाह्य चारयन्गः सह पशुपालबलश्चकूजवेणुं तद्व्रजस्त्रिया श्रुत्य वेणुगीतं स्मरोदयन् काश्चित्परोक्षं कृष्णस्य स्वसखीभ्योऽन्यवर्णयत् तद्वर्णायुतमाराब्धः स्मरन्तः कृष्णचोष्टतं नाशकं स्मरवेगेन विक्षिप्तमनसो नृप बर्हापीडं नटवरवपुकर्णयो कर्णिकारं बिभ्रदवासः कनककपिशं व्यजयन्ती च मालां रन्ध्रान् वेणोरधरसुदया पूरयन् गोपवृन्दैर्वृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः इति वेणुरवं राजन् सर्वभूतमनोहरं श्रुत्वा व्रजस्त्रियः सर्वा वर्णयन्त्योभिरेभिरे गोप्याचुः अक्षण्वतां फलमिदं न परं विदामः सख्यः पशूननुविवेशयतोर्वयस्यै वक्त्रं व्रजेशसुतयोरनुवेण जुष्टं येर्वानिपीतमनुरक्तकटाक्षमोक्षं च्यूतप्रबालबर्हस्तबकोत्पलाब्जमालानुपृक्तपरिधानविचित्रवेशौ मध्ये विरेजतुरलं पशुपालगोष्ठ्यां रङ्गे यथा नटवरो क्वच गायमानो गोप्यः किमाचरदयं स्म कुशलं स्म वेणोर्दामोदराधरसुधामपि गोपिकानां भुङ्क्ते स्वयं यदवशिष्टरसं हृदिन्यो यस्य त्वचोश्रममचस्तरवो यथार्या वृन्दावनं सखि भुवो वितनोति कीर्तिं यद्देवकीसुतपदाम्बुजलब्धलक्ष्मी गोविन्दवेणुमनुमत्तमयूरनित्यं प्रेक्ष्यादृशान्नुपरतान्यसमस्तसत्त्वं धन्यास्म मूढमतयोऽपि हरण्ययेता यानन्दनन्दनमपातविचित्रवेषम् आकर्ण्यवेणुरणितं सह कृष्णसारा पूजां दधुर्विरचतां प्रणयावलोकै कृष्णं निरीक्ष्य वनितोत्सवरूपशीलं श्रुत्वा च तत्कणितवेणुविचित्रगीतं देव्यो विमानगतया स्मरनुन्नसारा वृश्यत्प्रसूनकबराममुहुर्विनिभ्य गावश्च कृष्णमुखनिर्गतवेणुगीत पीयूषमत्तपटकर्णपुटे पिबन्त्य शावास्मतस्तनपय कवलास्मतस्तुर्गोविन्दमात्मनि दशाश्रुकला स्पृशन्त्य प्रायो बताम्बविहगा मुनयोपनेऽस्मिन् कृष्णे क्षुतं ततुदितं कलवेणुगीतम् आरुह्य ये ध्रुवभुजान् रुचिरप्रबालान् शृण्वन्त्यमीरितदिशो विगतान्यवाचः नद्यस्त्वदा तदुपधार्य मुकुन्दगीतमावर्तलक्षतमनोभवग्नवेगा
आलिङ्ग्यनस्तगतमूर्मिभुजैर्मुरारे गृह्णन्ति पादयुगलं कमलोपहारा दृष्ट्वा तपे व्रजपशंस रामगोपैरञ्जारयन्तमनुवेणुमदीरयन्तं प्रेम प्रविद्धोदितकुसुमावलीभिः सख्यर्विधात्य स्वपसाम्बुतादपत्रं पूर्णापुलिन्द्यौरुगाय पदाब्जराग श्रीकुङ्कुमेन दयितास्तनमण्डितेन तद्दर्शनस्मरुजस्तृणरूषितेन लिम्पन्त्याननकुचेषु जुहस्तदादिं हन्तायमद्रिवला हृदासवर्यो यद्रामकृष्णचरणस्पर्शप्रमोदः मानं तनोति सह गोगणयोरयस्तत्पानीयसूयवसवकन्दरकन्दमूलै गागोपकैरनुबरं नयतोरुदार वेणुस्वनेकलपदस्तनुवृत्ससख्य अस्पन्दनं गतिमतां पुलकस्तरूणां निर्योगपाशकृतलक्षणयोर्विचित्रम् एवं विधा भगवतो या वृंदावनचारिण वर्णयन्तो मिथो गोप्य क्रीडास्तन्मयतां ययुः जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वेणुगीतं नाम एकविंशोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सध्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ द्वाविंशोऽध्यायः। श्रीशुकवाच हेमन्ते प्रथमे मासि नन्दव्रजकुमारका चेरुर्हविष्यभञ्जानं कात्यायन्निर्जनव्रतम् आप्लुत्यामशिकालिन्द्या जलान्ते ज्योतितोरणे कृत्वा प्रतिकृतं देवीम् आजमानचर्नपशैकतिं गन्धेर्माल्ये सुरभिर्बलिभिर्धूपदीपकैः उच्चावचेष्योपहारे प्रबालफलतण्डुले कात्यायनि महामाये महायोगिन्नदीश्वरी नन्दगोपसुतं देवी पदं मे गुरुते नमः इति मन्त्रं जपन्त्यस्त्वा पूजां चक्रुकुमारका एवं मासं प्रथं चेरुकुमार्या कृष्णचेतसा भद्रकालीं समानचर्भूयान्नन्दसुधापथि ऊषस्यत्थाय गोत्रेष्वैरन्योन्याबद्धबाहवा कृष्णवच्चैर्जगुणयान् कालिन्द्यां स्नातुमन्वहं नद्यां कदाचिदागत्य तीरे निक्षिप्य पूर्वात् वासांसि कृष्णं गायन्त्यो बेयुः सलिले मदा भगवान् सदभिप्रेत्य कृष्ण योगेश्वरेश्वरः वेश्यैरावृतस्तत्र गतस्तत्कर्मसिद्धये तासां वासांसु बाधाय नीपमारुह्य सत्वरः असद्भिप्रसन्बाले परिहासमुवाचः अत्रागत्या बलाकामं स्वं स्वं वासः प्रगीयतां सत्यं ब्रवाणि नो नर्म यद्यूयं मृतकर्षता न मयोरितपूर्वं वा अनृतं तदिमे विदुः एकैकशः प्रदेच्छद्वं सहैवोतसमध्यमा तस्य तच्छेल्लुतं मुदश्च गोप्यः प्रेम परिप्लुतः पीडिता परीक्ष चान्योन्यं जातः सा निर्यहोत् एवं गोब्रवति गोविन्दे नर्मणाक्षप्तचेतसः आकण्ठमग्ना शीतो देवेपमानास्तमब्रुवन् मानयं भोकगुस्तात्वं नन्दगोपसुतं प्रियं जानी मोङ्गप्रजश्लाघ्यं देहि वासांसि बेपितः श्यामसुन्दरतेदाश्यः करवामतपोतितं देहि वासांस धर्मज्ञ नो चेद्राज्ञे प्रभामहे। श्रीभगवानुवाच भवत्यो यदि मेधाश्यो मयोक्तं वा करिष्यतः अत्रागत्य स्ववासांसि प्रतिच्छन्तो शुचिस्मृता ततो जलाशयात् सर्वा दारिका शीतवेपितः पाणिभ्यां योनिमाच्छाद्य प्रोत्तेरुशीतकर्षताः भवा भगवानाताभीक्ष शुद्धभावप्रसादितः स्कन्धे निधाय वासांसि प्रीतः प्रोवाच सस्मतिं यूयं व्यवस्त्रा यतपोधृभृताय व्यगाहते तत्तदेव हेलनं बद्ध्वा जलिम्बूर्निपनुत्तये स कृत्वा ममोघोपसनं प्रगीयताम् इत्यच्युतेना वेता प्रजाबला मत्वा व्यवस्त्राप्लवनं मृच्छतिं तत्पूर्तिकामा सदशेषकर्मणां साक्षात्कृतं नेमुरवद्यमृगीयथा तास्तथापनता दृष्ट्वा भगवान् देवकीसुतः वासांसिताभ्यप्रायच्छत् करुणस्तेन तोषतः दृढं प्रलब्धास्त्रपया च या पिता प्रस्थो विदा क्रीडनवच्चकारिता वस्त्राणि चैवाभृतान्यथाप्सतों तानाभ्यसूयन् प्रियसङ्गनिवृताः परिधाय स्ववासांसि प्रेष्ठसङ्गमसज्जिता गृहीतचत्तानोचेलुस्तस्मिन् लज्जायते क्षणाः तासां यज्ञाय भगवान् स्वपादस्पर्शकाम्या धतव्रतानां सङ्कल्पम् आहादामुदरोबलाः सङ्कल्पोऽपि साध्वो भवती नामदर्शनं मयानुमोदितः सोऽसौ सत्यो भवितुमर्हति न मय्यावेशतधियां कामः कामाय कल्पते भर्जिता क्वथताधाना प्रायो बीजायनेष्यते याताबला व्रजं सद्धा मये मारिंसदक्षपा यत्युद्दिश्य प्रथमदं चेरुरायार्चनं सति श्रीशुकवाच इत्यादिष्टा भगवता लब्धकामाकुमारिकाः ध्यायन्त्यस्तत्पदाम्भोजं कृच्छ्वा निर्विविशप्रजम् अथ गोपे परिवृतो भगवान् देवकीसुतः वृन्दावनाद्गतो दूरं चारयन्गासः कृजः यदाघार्कातपेतिग्मे छाया विश्वभिरात्मना आतपत्रादि अन्वीक्ष्य द्रुमानाः वृजोकसः हे स्तोक
कृष्ण हे अंसो श्रीदामान् सबलार्जुनः विशालर्षभ तेजस्विन् देवप्रस्थवरूथः पश्येते तान् महाभागान् परार्थैकान्तजीवितान् वातवर्षातपैतान् सयन्तो वारयन्ति नः अहो येषां वरं जन्म सर्वप्राण्यपजीवनं सौजनयस्यैव येषां वे विमुखा यान्ति नार्थिनः पत्रपुष्पफलच्छाया मूलवल्कलदारवेगन्धनिर्यासवस्था सवस्मास्ति त्वक्मे कामान् वितन्वते एतावज्जन्म साफल्यं देहिनामिह देषु प्राणैरथिर्ध्यावाचा श्रेय एवाचरे सदा इति प्रवालस्तवकफलपुष्पदलोत्करै तरुणां नम्न शाखानां मध्ये निजमुनां गतः कत्रगः पायत्वाप समृष्टा शीतलाशवाः ततोऽन्यपस्वयं गोपा कामं स्वादुपपर्जलं तस्यापने कामं चारयन्तः पशुन्नृप कृष्णरामापागम्य क्षदार्थायतमप्रभं जयश्रीमद्भागवतमहापुराणे पारंसां संहितायां दशमस्कन्धे पूर्वार्धे गोपीवस्त्रपहारो नाम द्वात्रिंशोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। अथ त्रयोविंशोऽध्यायः श्रीगोपावचो राम राम महावीर्य कृष्णदष्टनिबर्हण एष वै वादते क्षुण्णस्तच्छान्तिं कर्तुमर्हत। श्रीशुकवाच इति विज्ञापितो गोपैर्भगवान् देवकीसुतः भक्ताय विप्रभार्याय प्रसीदन्नदमब्रवीत् प्रयात देवजनं ब्राह्मणा ब्रह्मवादिनः सत्रमाङ्ग्रशं नाम हासते स्वर्गकाम्या तत्र गत्वोदनं गोपाय च तस्मद्विसर्जता कीर्तयन्तो भगवता आर्यस्य मम चावधाम् इत्यादिष्टा भगवता गत्वा याचन्तते तथा कृताञ्जलिपुटा विप्रान् दण्डवत्पतिता भुवि। हे भूमि देवाश्रणुतः कृष्णस्यादेशकारिणः प्राप्ताञ्जानीत भद्रं वो गोपान् नो रामचोदितान् गाश्चारयान्तापविदूरोदनं रामाच्युतो वो लसतो विवक्षतो तयोर्द्विजा ओदनमर्थनावर्तयति श्रद्धा च यो यच्च धर्मवित्तमा दीक्षाया पशुसंस्थाया सौत्रामण्या सत्तमा अन्यत्र दीक्षितस्यापि नानवस्रन्हि दृश्यति अत इति ते भगवात्याञ्च शृण्वन्तो पेन शुश्रुभो छद्राशा भूरि कर्माणो बालिशा वृद्धमानिनः देशः कालपृथग्द्रव्यं मन्त्रतन्त्रतुजोग्नयः देवतायमानश्च कृतधर्मस्यन्मयः तं ब्रह्म परमं साक्षात् भगवन्तमदोक्षजं मनश्च दृष्ट्वा दस्प्रज्ञामर्त्यात्मानो नर्मेरिरे न ते यदोमिति प्रोचर्नने तेन परन्तप गोपानिराशाः वृत्तेत्यो तथोचो कृष्णरामयो तदुपाकर्ण्य भगवान् प्रहर्ष्य जगदीश्वरः व्याजहारपनिर्गोपान् दर्शयल्लोकैककृतिं मां यापयत पत्नीभ्यः ससङ्कर्षणमागतां दास्यन्ते कामपन्नम्बस्निग्धा मय्युषताधिया गत्वादपत्नीशालायां दृष्ट्वा सेनासुलङ्कृता नत्वा तुज सुदीर्घोपा प्रश्रता इदमब्रवन् नमो भोविप्रपत्नीभ्यो निबोधतवचांसिनः यतो विदूरे चरता कृष्णे नेहे सदा वयम् आश्चार्यं स गोपालै स रामो दूरमागतः बभुक्षतस्य दस्यानं सानुगस्य प्रदीयतां श्रुत्वा च तमपायातं नित्यं तद्दर्शनोत्सुका तत्कथाक्षिप्तमनसो बहुभिर्जातसम्भ्रमाः चतुर्विधं बहुगुणम् अन्नमादाय भाजने अविशस्त्रो प्रिय सर्वाः समुद्राम्यवनं नगाः निषद्यमाना पदविर्भ्रातृभिर्बन्धुभिः सुते भगवत्तत्वमश्लोके दीर्घस्रुतकथाशयाः यमुनोपवने शोकनवपल्लवमण्डते विचरन्तं मृतं गोपैः साकृजं ददृशस्त्रियः श्यामं हिरण्यपर्धिं वनमाल्यपर्ह्यधातुप्रबालनटवेशमनव्रतांसे विन्यस्तहस्तमित्रेण धुनानमब्जं कर्णोत्पलालककपोलमुखाब्जहासं प्रायश्रुतप्रियतमोदयकर्णपूरे यस्मिन्नवग्नमनसस्तमथाक्षिरन्ध्रै अन्तः प्रवेशशुचिरं परिरभ्यतापं प्राज्ञं यथा विमतयो वजुर्नरेन्द्र तास्तथा त्यक्त सर्वासा प्राप्ता आत्मादिरक्षया विज्ञाया किल दिग्दृष्ट्वा प्राह प्रसदाननः स्वागतं वो महाभागा आश्रितां करवामकिं यन्नो दिदृक्षया प्राप्ता उपपन्नमिदं हिवः नन्वध्वामे कुर्वन्ति कुशलास्वार्थदर्शना अहेतुक्यव्यवहितां भक्तिमात्मप्रिये यथा प्राणबुद्धिमनस्वात्मादारापत्यधनादय यत्सम्पर्कात् प्रिया आसंस्ततः कोन्नपरप्रियः तद्यातदेवयनं पतयो वो द्विजातयः स्वशत्रं पारयिष्यन्ति यस्माभिगृहमेदिनः पत्न्य उचुः मैवं विवोर्हति भवान् गदितुं निशंसं सत्यं कुरुष्व निगमं तव पादमूलं प्राप्ता वयं तुलसीदामपदापदृष्टं केशे निवोढुमदिलङ्घ्य समस्तबन्धून् गृह्णन्ति नो न पतयः पितरो सदा वा न भ्रातृबन्धुसुहृद कुत एव चान्ये तस्मात् भवत्प्रपदयो पत्तात्मनाम्नो नान्या भवेत् गतिरन्दमतद्भिदेहि श्रीभगवानुवाच पदयो नाभ्यसूयेरन् पितृभ्रातृसुतादयः लोकाश्रवो वयोमेता तेवा अप्यनुमन्वते न प्रीतेनुरागाय यङ्गसङ्गो नृणाम्यः तन्मनोमय यज्ञानाम् आचरान्मामवाप्सतः श्रीशुकवाच इत्युक्त्वा द्विजपत्न्यस्त यज्ञवाटं पुनर्गताः ते चानसूयवस्त्राभिः स्त्रीभिः सत्रमपारयन् तत्रैकापि धृता भर्ता भगवन्तं यथाश्रुतं यदोपगुह्यो विजह्यो देहं कर्मानुबन्धनं भगवानपि गोविन्दस्तेनैवान्येन गोपनान् चतुर्विधेन श्वयित्वा स्वयं च बुभुजे प्रभुः एवं लीला नरवपुर्निलोकमनुशीलयन् रेमे गोपगोपीनां रमयन् रूपवाकृते अथानुस्मृत्य विप्रास्ते अन्वतप्यत्कृतागसा यद् विश्वेश्वरयोर्याञ्चान् महन्मा निर्विडम्बयो दृष्ट्वा स्त्रीणां भगवते कृष्णे भक्तिमलौकिकीम् आत्मानं च तया हीनमनुतप्ताव्यग्रहयन् दिग्जन्मनस्त्रिविद्वद्यां दिग्भृतं दिग्भव
प्रहग्यतां धिक्कुलं धिक्क्रियादाभ्यां दाक्षं विमुखा ये त्वदुक्षजे नूनं भगवतो माया योगिनामपि मोहिनी यद्वयं गुरुवो नृणां स्वार्थे मह्यमये द्विजाः अहो पश्यत नारीणामपि कृष्णे जगद्गुरो दुरन्ति भावं यो विद्यन् मृत्युपाशान् गृहाविदान् नासां द्विजाति संस्कारो न निवासो गुरापि न तपोनात्ममीमांसा न शोचं न क्रियाशुभा अथापि यत्तमश्लोके कृष्णे योगेश्वरेश्वरे भक्तिदृढान् चास्माकं संस्मारादिमतामपि ननो स्वार्थविमूढानां प्रमत्तानां गृहया अहो न स्मारयामास गोपवाक्ये सतां गतिः अन्यथा पूर्णकामस्य कैवल्याद्याशु साम्पदे ईशतव्ये किमस्माभिरीशस्येतद्विडम्बनं हित्वान्यान् भजतेयं श्रीपादस्पर्शाशया सकृत आत्मदोषापवर्गेण तद्या च जननमोहिनी देशकालपृथग्द्रव्यं मन्त्रतन्त्रतुजोग्नयः देवता यजमानस्य कृतधर्मस्य चिन्मयः स एष भगवान् साक्षात् विष्णुर्योगेश्वरेश्वरः जातो यदश्वत्यशृण्मय्यपि मूढान् विद्महे अहो वयं धन्यतमा येषां नस्तादृशी स्त्रिया भक्त्या या सम्मतिर्जाता अस्माकं निश्चलाहरौ नमस्तुभ्य भगवते कृष्णाय कुण्ठमेधसे यन्माया मोहितधिया भ्रमामः कर्मवर्त्मसु सवैन आद्य पुरुष स्वमाया मोहितात्मना अभिज्ञातानुभावानां चतुर्महतक्रमात् यदि स्वागमनस्कृत्य कृष्णे ते देव कृतहेलनः दिदक्षवोऽप्यच्युतयोः कंसात् भीतान् चाचलन् जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धपूर्वार्धे यज्ञपत्न्योद्धरणं नाम त्रयोविंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ चतुर्विंशोऽध्यायः श्रीशुकवाच भगवानपि तत्रैव बलदेवेन संयुतः अपश्यन्निव सन्गोपान् इन्द्रयागकृतोद्यमान् तदभिज्ञोऽपि भगवान् सर्वात्मा समदर्शनः प्रश्रियापनतो पृच्छत् वृद्धानन्दपुरोगमान् कथितामेव कोऽयं सम्भ्रमो वा उपागतः किं फलं कस्य चोद्देशः केन वा साध्यते मुखः एतद्ब्रूहि महान् कामो मह्यं शुश्रूषवेपितः न हि गोप्यं हि साधूनां कृत्यं सर्वात्मनामिह स्वपरदृष्टीनां मित्रोदास्तविद्युषावदासीनोर्वर्ज्य आत्मवत्स्योदच्यते ज्ञात्वा च कर्माणि जनो यमनुतिष्ठति विदुषः कर्मसद्दिश्या तथा न विदुषो भवेत् तत्र तावत् क्रियायोगो भवतां किं विचारितः अथवा लौकिकस्तन्मे पृच्छद साधुवन्यतां। नन्द उवाच पर्जन्यो भगवानेन्द्रो मेघस्तस्यात्मूर्तयः ते विवर्षन्ति भूतानां प्रीडनं जीवनं पयः तं तादवयमन्ये च वार्मोचां पतिमीश्वरं दब्बेस्तत्रेतसासद्धिर्यन्ते क्रतुभिर्नराः तत्शेषणोपजीवन्ति त्रिवर्गफलहेतवे पुंसां पुरुषकाराणां पर्जन्यफलभावनः य एवं विसृजेत् धर्मं पारम्पर्यागतं नरः कामाल्लोभात् भयाद्वेषा सवैनाप्नोति शोभनं। श्रीशुकवाच वचो निशम्य नन्दस्य तथान्येषां प्रजोकसामिन्द्राय मन्यं जनयन् पितरं प्राह केशवः। श्रीभगवानुवाच कर्मणा जायते जन्तु कर्मणैव विलीयते सुखं दुःखं भयं क्षेमं कर्मणैवाभिपद्यते अस्ति चेदीश्वरः कश्चित् फलरूप्यन्यकर्मणां कर्तारं भजते सोऽपि न यकर्तुः प्रवृत्तिः प्रबर्हिषः किमिन्द्रेणैः भूतानां स्वस्वकर्मानुवर्तिनाम् आनीशेनन्यथा कर्तां स्वभाववेदं शृणां स्वभावतन्त्रो हि जनः स्वभावमनुवर्तते स्वभावस्तमिदं सर्वं सदेवासुरमानुषं देहानुच्चावजाज्यन्तो प्राप्स्योत्रेति कर्मणा शत्रुर्मित्रमदासीनः कर्मैव गुरुरीश्वरः तस्मात् सम्पूजयेत् कर्म स्वभावस्तः स्वकर्मकृत् अंजसा येन वर्तेत तदेवास्य हि दैवतम्। आजीव्यैकवरं भावं यस्त्वन्यमुपजीवति न तस्मात् वन्द्यते क्षेमं जारं नार्यसि तथा वर्तेत ब्रह्मणा विप्रो राजन्यो रक्ष्यावश्य वैश्यस्तु वार्तया जीवे शूद्रस्तु द्विजसेवया कृषिवाणिज्यगोरक्षा कुसीदं तुर्यमुच्यते वार्ता चतुर्विधा तत्र वयं गोभृत्योनिशं सत्त्वं रजस्तम इति सत्युत्पत्त्यत्न हेतवे रजसोत्पद्यते विश्वमन्योन्यं विविधं जगत् रजसा चोदिता मेघा वर्षन्त्यम्बूनि सर्वथा प्रयास्तैरिव सद्यन्ति महेन्द्र किं करिष्यति नः पुरोजनपदा न ग्रामान् गृहा वयं नित्यं मनुकसस्तस्मात् वनशैलनिवासिनः तस्मात् गवां ब्राह्मणानाम् अदृश्यारभ्यतामखः य इन्द्रयागसंभारस्तैर्यं साध्यतामखः पच्यन्तां विविधा पाका सूपान्तापायसादयः संज्ञावापूपशस्कुल्य सर्वदोहश्च गुह्यतां हुयन्तामग्नयः सम्यक् ब्राह्मणे ब्रह्मवादिभिः अन्नं बहुविधं तेभ्यो देयं बोधेनुदक्षिणाः अन्येभ्यश्च चाण्डालपतितेभ्यो यथार्हतः यवसं जुगवं दत्त्वा गिरये दीयतां बलिः स्वलङ्कृता भुक्तवन्तः स्वनलिप्ता सवाससः प्रदक्षिणं च कृतो गोभिप्राणलपर्वतान् एतन्मम मतं तात क्रियतां यदि रोचते अयं गो ब्राह्मणाद्रीणां मह्यं जदयितो मखः। श्रीशुकवाच कालात्मना भगवता शक्रदर्पं जिघांसदा
प्रोक्तं निशम्य नन्दाद्य साधु रण्यन्त तद्वचः तथा च व्यवदभिदधु सर्वं यथा मधुसूदनः वाचयित्वा स्वस्तयनं तद्रव्येण गिरिद्विजान् उपयुक्तबलीन् सर्वान् आदृताय वशं गतां गोधनानि पुरस्कृत्य गिरिचक्रं प्रदक्षिणाम् आनाश्यनोडुदक्तानि तेजारुह्यसलङ्कृताः गोप्यश्च कृष्णवीर्याणि गायन्ति स्वद्विजासुषः कृष्णस्यान्यतमं रूपं गोपविश्रम्भणं गतः शैलोस्मेति बबन्भूरि बलिमातद्बृहद्बभूः तस्मै नमो प्रजने सह चक्रेत्मनात्मने अहो पश्यत शैलोऽसौ रूपिणोऽनुग्रहं विदात् एषोपजानतो मर्त्यान् कामरूपी वनौकसः यन्ति यस्मिन् नमस्यामः शर्मणयात्मनो गवाम् इत्यद्रेगो द्विजमखं वासुदेव प्रणोदितः यथा विधायं ते गोपाः सह कृष्णाव्रजं ययुः जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे चतुर्विंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। पंचविंशोऽध्यायः श्रीशुकवाच इन्द्रस्तदात्मनः पूजां विज्ञाय वेतां नृप गोपेभ्यः कृष्णनाथेभ्यो नन्दादिभ्यश्च गोपसगणं साम्वर्तकं नाम मेघानां चान्तकारिणाम् इन्द्रप्राचोदयत्कृद्यो वाक्यं चाहेशमान्यत अहो श्रीमद्माहात्म्यं गोपानां काननौकसां कृष्णं मर्त्यमुपाश्रित्य ये चक्रोर्देवहेलनं यथा दृढे कर्ममये कृतभिर्नामनोर्मिभिः मद्यावान्वेक्षकं हित्वा तितीर्षन्ति भवाण्डवं वाचालं बालशं शब्दम् अज्ञं पण्डितमानिनं कृष्णं मर्त्यमुपाश्रित्य गोपा मे चक्रय प्रियं येषां श्रियाबलिप्तानां कृष्णेनाध्मायतात्मना धनुतो श्रीमदस्तम्भं पशुन्नेतसंशयम् अहं चैरावतं नागम् आरुह्यनुप्रजेवजं मरुद्गणैर्भयः महावीर्ये नन्दगोष्ठजिघांस्या। श्रीशुकवाच इत्थं भगवदाज्ञप्ता मेघा निर्मुक्तबन्धना नन्दगोकुलमासारे पीडयामास रोजसा विद्योतमाना विद्युद्भिस्तनन्तः स्तनयत्नभिः तीव्रे मरुद्गणैर्नुन्ना बभ्रशौर्जलसर्कराः स्थूणा स्थूला वर्षधारा मञ्चत्वत्प्रेष्यवीक्षणसा जलौघे प्लाव्यमाना भूर्नादृश्यत्यतोन्नतम् अत्यासारातिवातेन पशवो जातवेपनः गोपा गोप्यश्च शीतार्ता गोविन्दं शरणं ययुः शिरसताश्च कायेन प्रच्छाद्याशारपीडिता वेपमाना भगवतः पादमूलमुपाययुः। कृष्ण कृष्ण महाभाग त्वन्नाथं गोकुलं प्रभोत्रातिमर्हसि देवान्नः कुपिताद्भक्तवत्सल शिलावर्षणपातेन हन्यमानमचेत निरीक्ष भगवान् मेने कुपितेन्द्रकतं हरिः आपर्त्यत्युल्बणं वर्षमतिवातं शिलामयं स्वयागेवतयभिहते स्माभिरन्ध्रो नाशाय वर्षति तत्र प्रतिपदिं सम्यक् आत्मयोगेन साधये लोकेशमाननामोढ्यादृश्ये श्रीमदं तमः नहि सद्भावयुक्तानां स्वराणामीश विस्मया मत्तो सदा मानभङ्गप्रशामायोपकल्पते तस्मान्मत्सरणं गोष्ठं मन्नाथं तत्परिग्रहं गोपाय स्वात्मयोगेन सोऽयं मे व्रताहित इत्युक्तैकेन हस्तेन कृत्वा गोवर्धनाचलं दधारलीलया कृष्णश्चत्राकमिव बालकः यथा भगवान् गोपान् हेमतात व्रजोकस यतोपजोषं सदा गिरिगर्तं सगोधनाः नत्रासे वकार्यो मध्वस्ताद्रिनपातने बातवर्षभेनालं तत्राणं विहितं हिवः तथा निर्विवशुरगर्तं कृष्णस्य सतमानसः यथावकाशं सदा यथावकाशं सदना सम्प्रजासोपजीविनः क्षत्रविधां सुखापेक्षां हित्वा तैर्व्रजवासिभिः वीक्षमाणो ददावद्रिं सप्ताहं नाचलत्पदाम् कृष्णयोगानुभावं तं निशाम्येन्द्रोऽपि विस्मितः निस्तम्भो भ्रष्टसङ्कल्पः स्वान् मेघान् सन्निवारयत् स्वखं व्यभ्रमदतादित्यं वातवर्षं च दारुणं निशाम्योपरतं निशाम्योपरतं गोपान् गोवर्धनधरो ब्रवीत् निर्यातत्यासं गोपास्त्रीधनार्वका उपारतं भातवर्ष्यं वदप्रायाश्रनं नगाः ततस्ते निर्ययुर्गोपा स्वं समादाय गोधनं शकटोढोपकरणं श्रीबालस्थविरासनैः भगवानपि तं शैलं स्वस्थाने पूर्ववत् प्रभो पश्यतां सर्वभूतानां स्थापयामास लीलया तं प्रेमवगान्ये तं प्रेमवेगान्निवृता व्रजोकसो यथा समीहो परिरम्भणादिभिः गोप्यश्च सस्नेहमपूजयन्मुदादध्यक्षताद्भिर्योजो सदा शुचः यशोदारोहिणी नन्दो रामश्च बलनाम्बरः कृष्णमालिङ्ग्य योजो राष्ट्रः स्नेहकातराः दिवि देवगणासाद्या सद्गन्धर्वचारणातुष्टुवरुमचस्तुष्टा पश्ववर्षाणि पार्थिव शङ्खदन्दवयो नेतुर्दिवि देव प्रणोदिताः जगुर्गन्धर्वपदयस्तम्बरो प्रमुखा नृपः ततोऽनुरक्ते पशवे परिसृतो राजन् स गोष्ठं सबलो व्रजध्वरि तथा विधान्यश्च कृतानि गोपिका गायन्त इयं वृत्तारतिस्पृशः जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे पंचविंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।
ओम नमो भगवते वासुदेवाय। षड्विंशोऽध्यायः। श्रीशुकवाच एवं विधानि कर्माणि गोपाकृष्णस्य वीक्षते अतद्वीर्यवदः प्रोचु समभ्यत्य सविस्मिताः बालकस्य देतानि कर्माण्यत्यद्भुतानि वे कथमर्हत्य सौजन्म ग्राम्यश्वात्मजुगुप्सितं यः सप्तहायनो बालः करणैकेन लीलया कथं बिभ्रद्गिरिवरं पुष्करं गजराडिव तोकेनामिलिताक्षेण पूतनायामहोजसा पीतस्तनः सह प्राणे काले नैव वयस्तनोः हिन्वतोदोषयानस्य मासस्य चरणावधक् अनोपतद्विपर्यस्तं रुदतः प्रपदाहतम् एकहायन आसीनो यमाणो विहाय सा दैत्येनीयस्तृणावर्तमहन् कण्ठग्रहातरं कच्चध्वेयङ्गवस्तेन्यै मात्राबद्धौलूखले गच्छन् अर्जुनयोर्मध्ये बाहुभ्यां तापपादयद्वने सञ्चारयन् वत्सांस रामो बालके पृतः हन्तुं कामं वकं दोर्भ्यां मुखतोरिं पाटयद् वत्सेषु वत्सरूपेण प्रविशन्तं जगांसया हत्वा निपातयत्येन कपित्थानि च लीलया हत्वा रासवदेतेयं तद्बन्धुश्च बलान्वितः चक्रे तालवनं क्षेमं परिपक्वफलान्वितं प्रलम्बं धातयत्वग्रं बलेन बलशालिना अमोचयद् ब्रजपशुन् गोपाशारण्यवन्वितः आशीविशदमाहेन्द्रं दवित्वाभिमदं हतान् प्रसायोद्वाशय यमुनां चक्रोऽसौ निर्विशोदकां दुस्तजश्चानुरागोऽस्मिन् सर्वेषां नो व्रजोकसां नन्दते तनयेष्वासो तस्याप्योत्पत्तिकः कथं स क्व सप्तहायनो बाल क्व मदा महाद्रिविव कमहाद्रेवधारणं ततो नो जायते शङ्का व्रजना तदवात्मजे। श्रीनन्दोवाच श्रूयतामेव च गोपाव्येतो शङ्का च वोर्भके एनं कुमारमद्यस्य गर्गो मे यद्वाचः वर्णाश्रयकलास्यासन् गृह्णुतो नियोगं तनु शुक्लो रक्तसदापीत इदानीं कृष्णतां गतः प्रागयं वसुदेवस्य क्वचिज्जातस्तवात्मजः वासुदेव ते श्रीमान् अविज्ञासं प्रचक्षते बहूनि सन्ति नामानि रूपाणि च शतश्रुते गुणकर्माणि रूपाणि तान्यहं वेदनो जनाः एष वश्रिय आदास्यद् गोपगोकुलनन्दनः अनेन सर्वदुर्गाणि यूयमञ्जस्तरिष्यत पुराणेन प्रजपते साधवो दस्युपीडिता अराजके रक्षमाणा जग्गिर्दस्युं समेधिता यैतस्मिन् महाभागा प्रीतिं कुर्वन्ति मानवा नारयोऽपि भवन्त्येतान् विष्णुभक्षिणवासुराः तस्मानन्दकुमारोऽयं नारायणसमगुणे श्रिया कीर्त्यानुभावेन तत्कर्मसु न विस्मयः इत्यध्यामां समादिश्य गर्गे च स्वगृहं गते मन्ये नारायणस्यांसं कृष्णमाक्लिष्टकारणं यदि नन्दवचः श्रुत्वा गर्गगीतं रजोकसां दृष्टसुतानुभावास्ते कृष्णश्यामत तेजसः मुदितानन्दमानर्चः कृष्णं जगतविस्मया देवे वर्षति यज्ञ विक्लवरुषा वज्राश्मपरसानिलै सीदत्पालपशुस्त्र्यात्मशरणं दृष्ट्वा नकं उत्पाट्यैककरेण शैलमबलो लीलोत्सलिन्द्रं यथा बिभ्रद्गोष्ठमपान् महेन्द्रमदभित्प्रियान्न इन्द्रो गवाम्। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वादे षड्विंशोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सध्यन्ति स याति परमां गतिम्। ॐ नमो भगवते वासुदेवाय। सप्तविंशोऽध्यायः। श्रीशुकवाच गोवर्धने धृतेशैल आसाराधक्षते ब्रजे गोलोकादाव्रजत्कृष्णं सुरभिशक्रैव च विविक्तोपसंगम्य व्रीडितकृतहेलना पस्पर्शपादयोरेनं किरीटेनार्कवर्चसा दृष्टस्वतानुभावस्य कृष्णश्यामित तेजसा नष्टत्रिलोकेशपदम् इन्द्र आह कृताञ्जलिः। इन्द्र उवाच विशुद्वसत्त्वं तवधाम शान्तं तपोमयं द्वस्तरजस्तमस्क मायामयोऽयं गुणसम्प्रवाहः न विद्यते ते गृहणानुबन्धः कुतो न तद्धेत वै शतत्कथा लोभादयो वे ये बुधलिङ्गभावा तथा विदण्डं भगवन् विवर्ते धर्मस्य गुप्ते खलनिग्रहाय पिता गुरुस्त्वं जगतामधीशो दुरत्य खालोपातदण्ड हिताय स्वेच्छातनवि समीयसे मानं विधन्वन् जगदीशमानिनां ये मद्विधाज्ञा जगदीशमानिनस्त्वं वीक्षकाले भयमाशतन्मदम् हित्वार्य मार्गं प्रभजन्त्यपस्पया इहा खलानामभितेनुशासनं सत्त्वं ममेश्वर्यमदप्रदस्य कृतागसस्ते विदुषप्रभावं क्षन्तुं प्रभुतारसिमूढचेतसो मेवं पुनर्भुवन्मतिरीशमे सति तवावतारो यमदोक्षजेह्य स्वयं हराणामुर्भारजन्मनां चमूपतीनामभायदेव भवाय यस्मच्चरणानुवर्तना नमस्तुभ्यं भगवते पुरुषाय महात्मने वासुदेवाय कृष्णाय सातुताम्पते नमः। स्वच्छन्दोपातदेहाय विशुद्धज्ञानमूर्ते सर्वस्मै सर्वबीजाय सर्वभूतात्मने नमः। मयेदं भगवन् गोष्ठ्या नासाय सारवायुवे श्रुतं विहते यज्ञे माननाति ब्रह्मण्यना त्वयेषानुगृहीतोऽस्मि दुस्तस्तम्भोव्रतोद्यम ईश्वरं गुरुमात्मानं त्वामहं शरणं गतः। श्रीशुकवाच एवं संकीर्तः कृष्णो मघोना भगवानमं मेघगम्भीरया वाचा प्रसन्नितमब्रवीत्। श्रीभगवानुवाच मया ते कार्यं भगवन् मघभङ्गोऽनुगृह्णता मदनुस्मृते नित्यं मत्यश्रेन्द्रश्रियावशं मामेश्वर्य श्रीमदान्धो दण्डपाणिं न पश्यति तं वृंश्यामे सम्पद्भ्यो यस्य चेच्छाम्यनुग्रहं गम्यतां शक्रभद्रं क्रियतां मेऽनुशासनं स्वीयतां स्वाधिकारेषु युक्तेर्वस्तं वर्जते अतः सुरभि कृष्णमाविवन्द्यं न स्वने स्वसन्तानैरूपमा स्वसन्तानैर्भावन्त्र गोपरूपणमीश्वरं श्रीसुरभिरुवाच कृष्णकृष्णमहायोगिन् विश्वात्मन् विश्वसम्भव भवतालोकनाथेन सनाथा वयमच्युत त्वं नः परमकं दैवं त्वं न इन्द्रो जगत्पदे भवाय भव गोविप्रदेवानां ये च साधवः
इंद्रम नस्वाभिषेक्ष्याम ब्रह्मणा नोदिता वयम् अवतीर्णोऽसु विश्वात्मन् भूमिर्भारानुपत्तये श्रीशुकवाच एवं कृष्णमुपामन्त्र्य सुरभिपयसात्मनः जलैराकाशगङ्गाय एतावत् करोद्धृतैः इन्द्रसुरशिवेशाकं नोदितो देवमातृभिः अभ्यषञ्चदाशार्हं गोविन्द इति चाभ्यधात् तत्रागतास्तुम्बरुनारदादयो गन्धर्वविद्याधरसिद्धचारणा जगुरीशलोकमलापहं हरेश्वराङ्गनः सन्ननिर्तुर्मदान्विताः तं दृष्ट्वा वरदेवनकायके तवो व्यवाकनश्चाद्भुतपस्पृष्टिभिः लोकापराम्यव्रतमाप्नुवन् गावस्तदा गामनियन्वयोद्धृतां नानारसौघासरितो वृक्षा आसन्मतस्रवा आकृष्टवच्योषधयो गिर्यो बिभ्रतन्मणिं कृष्णे विषक्त एतानि सत्त्वानि कुरुनन्दन निर्वैराण्यभवस्तात् क्रूडान्वपि निसर्गत इति गोकुलपदं गोविन्दमभिषिच्य सः अनुज्ञात यशक्रो वृतो देवादिवर्धवं यजश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे इन्द्रस्तुतिर्नाम सप्तविंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय। अष्टाविंशोऽध्यायः श्रीशुकवाच एकादश्यां निराहार समभ्यर्च्य जनार्दनं स्नातुं नन्दस्तु कालन्द्या द्वादश्यां जलमावसत् तं गृहीत्वा नयनवृत्य वरुणस्य सुरोन्तिकम् आवेग्याया सुरिम्बेलां प्रविष्टमुदकं निशि चक्रोशस्तं पश्यन्त कृष्णरामेति गोपका भगवान् सतुपस्मृत्य पितरं वरुणार्तं तदन्तिकं गतो राजन् स्वानामभयदो विभो प्राप्तं वीक्षं ऋषिकेशं लोकपालः सपर्या महत्या पूजयित्वा तद्दर्शनमहोत्सवः। श्रीवरुणोवाच अद्य मे निवृतो देहो देवार्थोऽधिगतः प्रभो तत्पादभाजो भगवन्नवापः पारमध्वना नमस्तुभ्यं भगवते ब्रह्मणे परमात्मने न यत्र श्रूयते माया लोकसृष्टिविकल्पना अजानता मामकेन मूढेन कार्यवेदना आनितोऽयं तव पिता तद्भवान् चिन्तमर्हति ममाप्यनुग्रहं कृष्ण कर्तुमर्हस्य गोविन्दनीयतामेष पिता ते पितृवत्सलः। श्रीशुकवाच एवं प्रसादितः कृष्णो भगवानीश्वरेश्वरः आदायागात् स्वपितरं बन्धूनां चावहन्मदं नन्दस्तुतेन्द्रियं दृष्ट्वा लोकपाला महोदयं कृष्णे च सन्नतिं तेषां ज्ञातेभ्यो विस्मितो ब्रवीत् ते त्वत्स्वक्यधियो राजन् मत्वा गोपास्तमीश्वरम् अभिनस्वगतिं सूक्ष्मापाधाय श्रीश्वरः यदि स्वानां स भगवान् विज्ञाय किल दृक्स्वयं सङ्कल्पसिद्धये तेषां कृपे तदचिन्तयं जनो वै लोकये तस्मिन् विद्या कामकर्मभिः उच्चापचासु गतिषु न वेदस्वां गतिं भ्रमन् यदि सञ्चिन्त महाभागा महाकारणिको हरिः दर्शयामास लोकं स्वं गोपानां तमसः परं सत्यं ज्ञानमनन्तं यद् ब्रह्मज्योतिसनातनं यदि पश्यन्ति मुनयो गुणापाये समाहिताः ते तु ब्रह्मरथं नीता मग्नाः कृष्णेन चोद्धृता ददृशुर्ब्रह्मणोलोके यत्र क्रूरोद्यगात्परा नन्दादयस्तु तं दृष्ट्वा परमानन्दनिवृतात् कृष्ण च तच्छन्दोऽपि स्तूयमानं सुविस्मिताः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अष्टाविंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय। एकोनत्रिंशोऽध्यायः रासपञ्चाध्यायी। श्रीशुकवाच भगवानपि दारात्रि शरदोत्फुल्लमल्लिका वीक्षणन्तो मनश्चक्रे योगमायामुपाश्रितः तदोडुराज ककुभकरेर्मुखं प्राच्याविलिम्पनरुणेन शन्तमयि शचर्षणीनामदगाशचो मृजन् प्रियः प्रियाया इव दीर्घदर्शनः दृष्ट्वा कुमतवन्तमखण्डमण्डलं रमाननाभं नवकुङ्कुमारुणं वनं च तत्कोमलगोपरञ्जितं जगोकलम्बामदशा मनोहरं निशं गीतं तदङ्गवर्धनं रजस्त्रियः कृष्णगृहीतमानसा आजग्मरन्योन्यमलक्षितोद्यमा स यत्र कान्तो जबलोलकुण्डलाः दिहन्त्योभियोगाश्चिद्दोहमित्वा समुत्सकाः पयोदश्रित्य संज्ञावमनद्वास्यापराययुः परिवेशयन्त्यस्तद्धित्वा पाययन्तः शिशून्पयः शुश्रूषन्त्य पदीन् काश्चिदश्नन्त्योपाश्रुभोजनं लिम्पन्त्यः प्रमृजन्तोऽन्यान्यन्त्यः काश्यलोचने व्यत्यस्तावस्त्रावरण काश्चित् कृष्णान्तकं ययुः तावार्यमाणा प्रतिभिः पितृभिर्भ्रातृबन्धुभिः गोविन्दा बृहदात्मानो नन्यवर्तन्तमोहिता अन्तर्गृहगता काश्चित् गोप्यो लब्धो विनिर्गमाः कृष्णं तद्भावनायुक्तो दध्युर्मीलितलोचनाः दुःसह प्रेष्ठभिरः तीव्रतापदुताश्वाः ध्यानप्राप्त्या चताश्लेषो निवृत्त्या क्षीणमङ्गलाः तमेव परमात्मानं जारपद्यापि सङ्गता जुहुर्गुणमयं देहं सद्य प्रक्षीणबन्धनाः। राजोवाच कृष्णं विदुः परं कान्तं न तु ब्रह्मतया मुने गुणप्रवाहो परमस्ताशां गुणध्यां कथं। श्रीशुकवाच उक्तं पुरस्तादेतत्ते चद्य सद्यं यथागतः दुषन्नपि ऋषिकेशं क्रमताधोक्षजप्रियाः नृणां निःश्रेयसार्थाय व्यक्तिर्भगवतोऽन्नप अव्यस्य प्रमेयस्य नरगुणस्य गुणात्मनः कामं क्रोधं भयं स्नेहं ऐक्यं सौहृदमेव च नित्यं हरो विदधतो यान्ति तन्मयतां हिते न चैवं विस्मयकार्यो भवता भगवत्यजे योगेश्वरेश्वरे कृष्णे यत् एतद्विमुच्यते तादृष्ट्वान्तिकमायाता भगवान् मृजयोषता अवदद्भवतां श्रेष्ठो वाचः पेशैर्विमोहयन्
श्रीभगवानुवाच स्वागतं वो महाभागः प्रियं किं कर्वाणि वः प्रयस्यानभयं क्वचित् ब्रूतागमनकारणं न जन्येषा घोररूपा घोरसत्त्वनिषेविता प्रतियात प्रजम्नेह स्थेयं स्त्रीभिः सुमध्यमाः मातरः पितरः पुत्रा भ्रातरः पतयश्च वः विचिन्वन्ति ये पश्यन्तो माकडभं बन्धुसात्वसं दृष्टं वनं कुसमितं राकेशकररञ्जतं यमुनानिललीलैः तरुपल्लवशोभितं तदयातमाचरं गोष्ठं शुश्रूषद्वंपतींशति क्रन्दन्ति वत्सा बालाश्च तान् पायत दुह्यत अथवा मदविस्नेहाद् भवत्यो यन्त्रताशया आगतायोपपन्नं व प्रीयन्ते मय्यन्तवः भर्तुः शुश्रूषणां स्त्रीणां परधर्मो यमाया तद्बन्धूनां च कल्याण्या प्रजानां चानुपोषणं दुःशीलो दुर्भगो वृद्धो जडो रोग्याधनो विवापति श्रीवीर्नहातव्यो लोके सुभिरपातकी आस्वर्गमय शस्यं च फल्गु गच्छं भयावहं जुगस्सुतं च सर्वत्र औपपत्यं कुलस्त्रियाः श्रवणादर्शनाध्यानान् मयि भावोऽनुकीर्तनात् न तथा सन्निकर्षेण प्रतियात ततो गृहान् श्रीशुकवाच इति विप्रियमाकर्ण्य गोप्यो गोविन्दभाषितं प्रसन्नावग्नसङ्कल्पाच्यन्तमापुरद्रत्यां यत्त्वा मुखान्यवश च स्वसनेन स्वस्यद्बिम्बाधराणि चरणेन भवं लिखन्त्य अस्त्रैरुपातमशवे कुचकुङ्कुमाने दस्त्रविजन्त्युर्दुःखभरास्मतूष्णीं प्रेष्ठं प्रियतरमिव प्रतिभाषमाणं कृष्णं ददर्थविदर्थ्यत सर्वकामा नेत्रे विमृज्य तदितोपहति स्म किञ्चित् सङ्ग्रं भगद्गदगिरो ब्रुवतानुरक्ताः गोप्यौचुहुमेवं विभोरति भवान् गदितुं न शंसं सन्तञ्च सर्ववशयास्तव पादमूलं भक्ता भजस्व दुर्वग्रहमात्यजास्मान् देवो यथादिपुरुषो भजते मुमुक्षोन् यत्पत्यपत्यश्रद्धामनुवृत्तिरङ्गस्त्रीणां स्वधर्म इति धर्मविधात्वयोक्तम् अस्त्वैवमेतदुपदेशपदे त्वयि शे प्रेष्ठो भवास्तनुवृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयिरतिं कुशलास्वात्मन्नित्यप्रियपति सदादिभिरार्तिदैकिं तन्ना प्रसीद परमेश्वरमास्मचन्द्या आसां भृतां त्वयि चिराद्रविन्दनेत्र चित्तं सुखेन भवता प्रहतं गृहेषु यन्निर्व्यशत्यतुकरा विग्रीव्यकृत्ये पादौ पदं न चलस्तव पादमूलात् याम कथं व्रजमतो गर्भाम किं वा सञ्चाङ्ग्यनस्त्वदरामृतपूरकेण हासाबलोककलगीतजुयच्छयाग्निं नो चेद्वयं विरहजाग्निपयुक्तदेहा ध्यानेन याम पदयो पदवीं सकेते यर्ह्यं वजाक्ष तव पादतलं रमाया दत्तक्षणं क्वचिदरण्यजनप्रियस्य अस्प्राक्मतत्प्रभृतिनान्यसमक्षसङ्गस्तातं त्वया भ्रमिता वतपारयामः सीर्यत्पदाम्बुजरजश्चकमेतुलस्य लब्ध्वा विवक्षसि पदं किल भृत्यजुष्टं यस्यास्ववीक्षणकृतेऽन्यसुरप्रिया तद्वद्वयं च तव पादरजप्रपन्ना तन्ना प्रसीद व्रजनार्दनतेङ्घ्रिमूलं प्राप्ता विसृज्य वसति स्तुतपासना सा तत्सुन्दरस्मृतनिरीक्षणतीव्रकाम तप्तात्मनां पुरुषभूषणदेहिदास्यं वीक्ष्यालकावृतमुखं तपकुण्डलश्रीगण्डस्थलाधरसुदं हस्तावलोकं दत्ता वयं च भुजदण्डयुगं विलोक्य वक्षश्रियैकर्मणं च भवाम दास्यः कास्रङ्गदे कल्पदा यतमूर्जितेन सम्मोहितारिचरतान् जले त्रिलोक्यां त्रैलोक्यसौभगविदं च निरीक्षरूपं यद्गौद्विजद्रोमगाकुलकान्यबिभ्रत् व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथादिपुरुषः स्वलोकगोप्ता तन्नो निदेहि करपङ्कजमार्दबन्धो तप्तस्तनेषु चरस्सु च किङ्करीणां श्रीशुकवाच इति विक्लपितं तासां श्रुत्वा योगेश्वरेश्वरः प्रयश्यसदयं गोपीरात्मा रामोऽप्यरीरमत् ताभिः समेता विरदार्ज्येष्टत प्रियक्षणोत्फुल्लमुखाविरच्युतः उदारहासद्विजकुन्दतीति ते विरोचदेणाङ्कैवोडविभृता उपगीयमान उदगायन् वनिता शतयूतभः मालां बिभ्रद्वैजयन्तीं व्यचरन्मण्डयन् वनं नद्यापुलनमाविश्य गोपी विरहिमबालुकम् रेमे तत्र लानन्द कुमुदामोदवायुना बाहुप्रसारपरिरम्य करालकोरु नेविस्तनालभनर्मनखाग्रपाते शैल्यावलोकसुतेर्वृजसुन्दरीणावत्तं मयन् नृतिपतिं रमयाञ्चकार एवं भगवतः कृष्णा लब्धमाना महात्मना आत्मानं मे निरेस्त्रीणां मानन्योपदिकं भुवि तासां तत्सौ भगवतं वीक्षमानं च केशव प्रशमाय प्रसादाय तत्रैवान्तरधीयत यजश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवतो रासक्रीडावर्णनं नाम 39 श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वं नरः संकल्पास्तस्य सत्यन्ते सयाति परमां गतिम्। अथ 30 श्रीशुकवाच अन्तर्हिते भगवती सहसैव व्रजाङ्गनः तप्यस्तमचक्षाणः करण्य इव यूतवं गत्यानुरागस्मिता विभ्रमे क्षितेर्मनोरमालापविहारविभ्रमे आक्षिप्तचित्ता प्रमदारमापदेस्तास्तावज्येष्ठा जगुरुस्तदात्मकाः कतस्मतप्रेक्षणवासनादिषु प्रिया प्रियश्च प्रतिरूढमूर्तिः असाभिहं चित्तबलास्तदात्मिका न्यवेदिषु कृष्णविहारविभ्रमाः गायन्त्योच्चैरममेव संगतां विचिक्यरन्मक्तकवद्वनाद्वनं प्रप्रच्छदाकाशवदन्तरं बहिः भूतेषु सन्तं पुरुषं वनस्पतीन् दृष्ट्वा क्वचिदश्वत्थप्लक्षण्यक्रोधनमनानन्दशूनुर्गतो हत्वा प्रेमहासावलोकनैः क्वचित् कुरबकाशोको नागपन्नागचम्पका रामानुजो मानिनीनामितो दर्पहरस्मृतः क्वचित् तुलसीकल्याणी गोविन्दचरणप्रिये सहत्वालिकुलेर्व्यप्रदृष्टस्तेति चतुःपुरयच्युतः मालत्यदर्शिभः क्वचिन्मल्लिके जातियोतिके प्रीतिवो प्रीतिं भोजनयन्यात करस्पर्शेन माधव
चूतप्रियालपनशासनको विदार जम्बर्कबिल्लुबकुलाम्रकदम्बनीपायन्ये परार्थभवका यमनोपकूला संसन्तु कृष्णपदवीं रहितात्मनां न किं ते कृतं चितपो बदकेशवाङ्घ्रि स्पर्शोत्सवोत्प्लुकताङ्घ्रिरुहिर्विभासि अप्यङ्गसम्भवरक्रमविक्रमाद्वा आहो वराहवपुष परिरम्भणेन अप्येण पत्नीपगता प्रियेह गात्रे स्तन्वन्दृशां सखिसुनेर्वृतिमच्युतो वः कान्ताङ्गसङ्गकुजकुङ्कुमरञ्जिताय कुन्द्यस्रजकुलपतेर्हवादिगन्ध बाहुं प्रियां स्वपधाय गृहीतपद्मो रामानुजस्तुलसिकालिकुलेर्मदान्धे अन्वीयमानेह वस्त्रवप्रणामं किम्बाभिनन्दति चरन् प्रणयावलोकै पृच्छते मलदाबाहुनप्यश्लिष्टा वनस्पते नूनं तत्कृतस्पृष्टा ब्रभ्यत् तत्पुलकान्यः यत्यन्मत्तवजोगोप्य कृष्णान्वेषणकातरा लीलाभगवतस्तास्ता यनो चक्रस्तदात्मकाः तस्याश्चत्पूतनायन्त्या कृष्णायन्तव्यवस्तुनं तोकायत्वारदन्तन्या पदा हंसकटायतीं दैत्यायत्वा जहारान्यामेका कृष्णार्वभावनं रङ्गयामास गाप्यङ्ग्री कर्षन्ते घोषनिस्वनैः कृष्णरामायते द्वे तु गोपायन्तिश्च काश्चन वत्सायतिं हन्ते चान्या तत्रैकातोपकायतिम् आहूय दूर्गायद्वत् कृष्णस्तमनुकुर्वतीं वेणुं कुणन्ति क्रीडन्ति मन्या संसन्ति साध्विति कश्यांश्च स्वजम्नश्य चलन्त्याः प्राणनो कृष्णो हिं पश्यदगतिं ललितामिति तन्मनाः मावेष्टवादवर्षाभ्यां तत्राणं विहितं मया यत्युक्तैकेन हस्तेन यतन्त्युन्यतदेम्बरम् आरव्येका पदाक्राम्य सरस्याः परं नृपा दृष्ट्वा हे गच्छ जातोऽहं खलानां ननदण्डध्रेक् तत्रैकोवाच हे गोपा दावाग्निं पश्यतोल्बणं चक्षुंस्याश्वपदध्वम्बपदाश्ये क्षेममञ्जसा मध्वान्यया स्रजा काचित् तन्मी तत्र उलूखले भीता स्वदिक्पदायाश्चं भेजे भीतिविडम्बनम् एवं कृष्णं पृच्छमाना वृन्दावनलतास्तरुन् मृजक्षद्वनोद्देश्य पदानि परमात्मनः पदानि व्यक्तमेतानि नन्दसूनुर्महात्मना लक्ष्यन्ति हि ध्वजाम्भोज वज्राङ्कुशवादिभिः तैस्तैपदेस्तत्पदवीन् अन्वेच्छन्त्योकृतो बलाः मध्वापदे सुव्यक्तानि विलोक्यार्ता समब्रुवन् कस्यापदानि चैतानि याता यातनन्दसूनुना सन्न्यस्तप्रकोष्ठाय करेणोकरणाय यथा अनयाराधितो नूनं भगवान् हरिरीश्वरः यन्नो विहाय गोविन्दः प्रीतो यामनयद्रः धन्याहो अमि आल्यो गोविन्द्याङ्ग्रब्जरेण वः यानब्रह्मेश्वरमादेवी दधुर्मूर्ध्य तस्य अमूनि नक्षोभं कुर्वन्त्यच्चेपदानि यद् एकापहत्य गोपीनां रहो भङ्क्ते च ताधरं न लक्ष्यन्ते पदान्यत्र तस्या नूनं तृणाङ्कुरेख्यद्यस्वजाताङ्ग्रतलामन्निन्ये प्रेयसीं प्रिय यमान्यधिकमग्नानि पदानि वहतो पदं गोप्या पश्यत कृष्णस्य भाराक्रान्त्यस्य कामिनः अत्रावरोपिता कान्ता पुष्पेतुर्महात्मना अत्र प्रसूनावचः प्रियार्थे प्रेयसा कृतः प्रपदाक्रमणे एते पश्यता सकले पद केशप्रसादनं तत्र कामिन्या कामिना कृतं तानि चूडयिता कान्ताम् उपविष्टं यद्ध्रुवं द्वेमेतया चात्मरता आत्मा रामोऽप्यखण्डितः कामिनां दर्शयन् दैन्यं श्रीणां चैवदरात्मताम् इत्येवं दर्शयन्तस्ताश्चैरुगोप्यवचेतसः यां गोपीमनयत्कृष्णो विहायान्या श्रियो वने सा च मेने तदात्मानं वरिष्ठं सर्वयोषदां हत्वा गोपी कामयाना मामसो भजते प्रियः ततो वत्वा मनोद्वेषं धृत्वा केशवमब्रवीत् न पारेऽहं जलतं नयमां यत्र ते मनः एवमुक्तः प्रियामाह स्कन्ध आरुह्यतामिति ततश्चान्तर्दधे कृष्ण सा वधूरन्मतप्यता हा नाथर्मणप्रेष्ठ क्वासि क्वासि महाभज दास्यासे कृपणायामे सखे दर्शय सन्निधिं आन्वेच्छन्त्यो भगवतो मार्गं गोप्यो विदूरता ददृशोऽपि विश्लेष मोहितां दुःखतां सदे सखीं तया कथितमाकर्ण्य मानप्राप्तिं च माधवात् अमारं च दौरात्म्यं विस्मयं परमं ययुः ततो विषण्वनं चन्द्रज्योत्स्ना यावद्विभाव्यते तमः प्रविष्टमालक्ष्य ततो निविव्रतश्रियः तन्मनस्कास्तदालापस्तद्विचेष्टास्तदात्मका तद्गुणानेव गायन्त्यो नात्मा गाराणि सस्मरुः पुनः पुलिनमागत्य कालन्द्या कृष्णभावनः समवेता जगो कृष्णं तदा गमनकाङ्क्षिताः जय जय श्रीमद्भागवते महापुराणे पारम संहितायां दशम स्कंदे पूर्वार्धे रासक्रीडायां कृष्ण अन्वेषणं नाम त्रिंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सद्यन्ते स याति परमां गतिम् ओं नमो भगवते वासुदेवाय एकत्रिंशोऽध्याय गोप्यौचुः जयति तेऽधिकं जन्मना व्रज श्रयत इन्दिरा शश्वदत्र हि द्वैतदृश्यतां दिक्षुतावकास्त्वयि धृता सबस्त्वां विचिन्वते शरदुदासये साधुजात सत्सरसिजोदर श्रीमुषादृशा सुरतनाथ ते शुल्कदाशिका वरदनिघ्नतो नेह किं वद विषजलाप्ययाद्व्यालराक्षसाद्वर्षमारुताद्व्यद्युतानलात् वृषभयात्मजाद्विश्रुतो भयादृषभते वयं रक्षतामुः न खलु गोपिकानन्दनो भवानखिलदेहिनामन्तरात्मदृग्विखनसार्थितो विश्वगुप्तये सखौ देवान् सात्वतां कुले विरचिता भयं वृष्णधुर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहि
तेन श्रीकरग्रहं व्रजजनार्तिहं वीरयोषितां निजजनस्मयध्वंसनस्मिता भज सखे भवत्किङ्करिस्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचेषु न गृन्धे रक्षयं मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरमा वीरमय्यतेरदरसीधुनाप्याययस्वन तव कथामृतं तप्तजीवनं कविविरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जना प्रहसितं प्रियप्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं गृहसि संविदोर्यारदिस्पृशकुहकनो मनः क्षोभयन्ति चलसि यद्व्रजाच्चारयन् पशून्नलिनसुन्दरं नाथ ते पदं शिलतृणाङ्कुरैः सीदतीति न कलिलतां मनः कान्तगच्छति दिनपरीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रतावृतं घनरजस्वलं दर्शयन् मुहुर्मनसि न स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणिनस्तने स्वर्पयादिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मारणं नृणां इतरवीरनस्ते धरामृतम् अटति यद्भवानन्विकारणं त्रुटिर्युगायते श्याम त्वां पश्यतां कुटिलकुन्तलं श्रीमुखं च ते जडौ दीक्षतां पक्ष्मकृदृशां पतिसुतान्वयभ्रातृबान्धवान् अतिविलङ्घ्यतेऽन्त्यच्युता गता गतिविदस्तवोद्गीतमोहिता कितवियोषिता कस्त्यजेन्निशीरहसि संविदं रिच्छयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदुरश्रियो वीक्षधामते मुहुरतिस्पृहा मुह्यते मनः व्रजवनौकसां व्यक्तिरङ्गते वृजनहन्त्रलं विश्वमङ्गलं त्यजमनाकचनस्त्वत्स्पृहात्मनां स्वजनयद्रुजां यन्निषूदनं यत्ते सुजातचरणाम्बुरुहं स्तनेषु भीताशने प्रियदधीमहि कर्कशेषु तेनाटवीमटसि तद्व्यथतेन किंचित् पूर्वादिविरभ्रमतिधीर्भवदायुषां न जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नाम 31 श्रीराधा गोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नर संकल्पास्तस्य सध्यन्ते स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय तद्वात्रिंशोऽध्यायः श्रीशुकवाच यदि गोप्य प्रगायन्त प्रर्पन्तस्य चत्रदारोदोषस्वरं राजन् कृष्णदर्शनलालसा तासामाविरभूषौरि स्मयमानमुखाम्बुजः पीताम्बरधरसग्भि साक्षान् मन्मथमन्मथः तं विलोक्यागतं प्रेष्ठ प्रत्युत्पल्यदृशोबलाः उत्तरस्थर्युगवत्सर्वास्तन्मः प्राणमिवागतं काचित्करामजं शौर्ये जगृहञ्जलनामदा काचिद्दधार तद्वाहं मनसे मंसे चन्दनरूषितं काचिदञ्जलिनागृह्णा तन्वी चाम्बूताम्बूलचर्वितम् एका तदङ्घ्रिकमलं सन्तप्तास्तनयोरधात् एका भ्रुकुटिमावद्य प्रेमसङ्ग्रमविवलापघर्णीवेक्षत्कटाक्षेपे सन्दष्टदशनच्छदा आपरानिमिषद्रग्भ्यां दुषाणादन्मुखाभजम् आपीतमतिनातृप्त्य सन्तस्तच्छृणं यथा त्वं काचिन्नेत्ररन्ध्रेण हृदिकृत्य निमील्य च पुलकाङ्ग्रपगय्यास्य योगीवानन्दसम्प्लदा सर्वास्ताकेशबालोक परमोत्सवनिवृताः जहृविरहजं तापं प्राज्ञं प्राप्य यथा जनाः ताभिर्विदुतशोकाभिर्भगवानच्युतो वृतः विरोचतादिकं तात पुरुषशक्तिभिर्यथा ता समादाय कालन्द्या निर्विश्य पुलनं विभो बेकसत्कुन्दमन्दार सुरभ्यनिलषट्पदं शरच्चन्द्रांशु सन्दोहद्वस्तदोषातमशवं कृष्णाया हस्तत्रलाचितकोमलबालकं तद्दर्शनाह्लादविधूतयद्रुजो मनोरथान्तं श्रुतियो यथायुः स्वैरुत्तरीये कुचकुङ्कुमाङ्क्षिते रचे कृपन्नासनमात्मबन्धवे तत्रोपविष्टो भगवान् सईश्वर योगेश्वरान्तरिकल्पितासनः चकास गोपी परिषद्गतोर्चितश्चैलोक्यलक्ष्मेकपदं वपुर्दधा सवाजेत्वा तमनङ्गदीपनं सहासलीले क्षणविभ्रमभ्रमा संस्पर्शनेनाङ्गकृताङ्गस्तया संस्नस्ते ईषत्कुपितावभासरे गोप्यौचो भजतो न भजन्त्येक एक एतद्विपर्यं यो भयाश्च भजन्त्येक एतन्न बुरुहि साधुभो श्रीभगवानुवाच मिथो भजन्ति ये सख्याः स्वार्थे कान्त्योद्यमाहितेन तत्र सौर्धं धर्मः स्वार्थार्थं तद्विदान्यथा भजन्त्य भजतो ये वे करुणापितराव यथा धर्मो निरपवादोत्तर सौरदं च समध्यमाः भजतो विनवेके च भजन्त्य भजत कुतः आत्मा राम युक्तकामा अकृतज्ञा गुरुद्रः नाहं तु शक्य भजतोऽपि जन्तुन् भजाम्यमीषामनुवृत्तिवृत्तये यथा धनो लब्धधने विचष्टे तच्चन्तयान्यन्निवृतो न वेद एवमदर्थो जतलोकवेद स्वानां हि भौमय्यनुवृत्ते बला मया परोक्षं भजता निरोहितम् आसोहितं महारथ तत्प्रियं प्रिया न पारयेऽहं निरवद्य संज्ञां सुसाधुकृत्यं विबुधायुषापि वः यामा भजन्तुर्जरगृहे शृङ्खला संवृश्य तद्वा प्रत्यादु साधुना। जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीस्वान्तनं नाम 32 श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।
अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सध्यन्ति स याति परमां गतिम्।